गनाना महे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च mm. हिरण्ययेन स वितारथेन देवो याति भुवना विपश्यन् अग्निम् दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रितो यञ यज्ञियम् भागमेतुरायस्पोषायजमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः आप्यायस्व समे तु ते विश्वतः सोम वृष्णियम् अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः तक्षती एकपदी द्विपदि स चतुष्पदी अष्टापदी नवपदे बभूवुषी सहस्राक्षरपरमे व्योमन् ओ प्रत्यधिदेवता सहिताय सोमाय नमः अग्निर्मूर्ध्वादिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम्सि जिन्वती स्यो ना पृथिविभवा नृक्षरनिवेशनी यच्छ नः शर्म सप्रथा क्षेत्रस्य पतिना वयगुम् हिते नेव जयामसि गामश्वम् पोषयित्मास नो मृडातीदृशे ओ सहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु च ロナகன்வഗ്గස්්වාപിතරං യുവానමන්ବାതാകും చేత్వైతন্তুమేతం ఋதம் விஷ்ணுர்விచక్రమేத்ரேதானிததேపதம் சமூഢமస్యபாகம் சுரே विष्णो रराटमसि विष्णो ओः पृष्ठमसि विष्णोऽस्न्यत्रे एस्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ प्रत्यधिदेवता सहिताय बुधाय नमः बृहस्पते अतियदर्यो अर्हा अद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासुद्रमिनन्ध्ये हि चित्रम् इन्द्रमरुत्व इह पाहि सोमञ् अपि तस्य तव प्रणीति तव शूरशर्मन्नावि विवासन्ति कवयः सु यज्ञाः ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विषीमतः सुरुचो वेन आवहा स बुद्धिया उपमा अस्य विष्ठा सतश्च यो निमसतश्च अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ प्रवः शुक्राय भरद्वं भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैव्यानि मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इंद्राणी मासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वतस्परिहवामहे जने एभ्यः अस्माकमस्तु केवलः अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु प्रजापते प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयीणा यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्त्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व ओ प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृधः mm. सखा कया, mm. कया सचिष्ठया वृता आयङ्गौः mm. पृश्निरक्रमेदसनन्मातरम् पुनः mm. प्रयन् प्रयान्सुवः यत्ते देवे निरृतिरबबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ अधिदेवताप्रत्यधिदेवतासहिताय राघवे नमः केतुम् केतवे, के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीना मृषिर्विप्राणाम् मयिषो ्येनो गृध्या नागस्वधितिर्वनागुम् सोमः पवित्रमत्येति रेभङ्गे स चित्रचित्रञ्चितयन् तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् रयिम् पूर्ववीरम् बृहन्तम् चन्द्र चन्द्राभिर्गृणते यू ओ प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः